नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 38 सर्गः। रामास्त्रमहिमा। कदाचित् अव्यकं वीर्यात् पर्यटन् पृथिवीमिमां बलं नागसहस्रस्य धारयन् पर्वतोपमः नीलजीमुदसङ्काशः तप्तकाञ्चनकुण्डलः भयं लोकस्य जनयन् किरीटी परिगायुधः व्यचरं दण्डकारण्ये ऋषिमांसानि भक्षयन् विश्वामित्रोदधर्मात्मा मद्वित्रस्तो महामुनिः स्वयं गत्वा दशरथं नरेन्द्रम् इदमब्रवीत्। असौ रक्षतु मां रामः पर्वकाले समाहितः मारीचान्मे भयं घोरं समुत्पन्नं नरेश्वर इत्येवमुक्तो धर्मात्मा राजा दशरथस्तथा प्रत्युवाच महाभागं विश्वामित्रं महामुनिं बालो 12 वर्षोऽयम् अकृतास्त्रच्च राघवः कामं तु मम यत्सैन्यं मया सह गमिष्यति बलेन चतुरङ्गेन स्वयमेत्य निशाचरान् वदिष्यामि मुनिश्रेष्ठ शत्रूंस्तव यथेप्सितम् इत्येवमुक्तः स मुनिः राजानं पुनरब्रवीत्। रामानान्यद्बलं लोके पर्याप्तं तस्य रक्षसः देवतानामपि भवान् समरेष्वभिपालकः आसीत्तव कृतं कर्म त्रिलोके विदितं नृप काममस्तु महत्सैन्यं तिष्ठत्विह परन्तप बालोऽप्येष महातेजाः समर्थस्तस्य निग्रहे गमिष्ये राममादाय स्वस्तितेस्तु परन्तप एवमुक्त्वा तु स मुनिः तमादाय नृपात्मजं जगाम परमप्रीतः विश्वामित्रस्वमाश्रमं तं तदा दण्डकारण्ये यज्ञमुद्दिश्य दीक्षितं बभूवोपस्थितो रामः चित्रं विस्पारयन् धनुः अजातव्यञ्जन श्रीमान् पद्मपत्रनिपेक्षणः काकपक्षधरो धन्वी शिखीकनकमालयां शोभयन् दण्डकारण्यं दीप्तेन स्वेन तेजसा अदृश्यत ततो रामः बालचन्द्र इवोदितः ततोऽहं मेघसङ्काशः तप्तकाञ्चनकुण्डलः बलिदत्तवरो दर्भाद् आजगाम तदाश्रमं तेन दृष्टप्रविष्टोऽहं सहसैवोद्यतायुधः मां तु दृष्ट्वा धनुःसज्जम् असम्प्रान्तश्चकारसः अवजानन्नहं मोहात् बालोऽयमिति राघवं विश्वामित्रस्य तां वेदिम् अभ्यधावं कृतत्वरः तेन मुक्तस्ततो बाणः शितशत्रुनिबर्हणः तेनाहं ताडिदक्षिप्तः समुद्रे शतयोजने नेच्छदातादमां हन्तुं तदा वीरेण रक्षितः रामस्य शरवेगेन निरस्तोकमचेतनः पादितोऽहं तदा तेन गम्भीरे सागराम्बसि प्राप्य संज्ञां चिरात्ताद लङ्कां प्रति गतः पुरीम् एवमस्मि तदा मुक्तः सहायास्तु निपातिताः अकृतास्त्रेण बालेन रामेणाक्लिष्टकर्मणा तन्मया वार्यमाणस्त्वं यदि रामेण विग्रहं करिष्यश्यापदं घोरां क्षिप्रं प्राप्स्य न शिष्यसि क्रीडारतिविधिज्ञानं समाजोत्सवदर्शिनां रक्षसां चैव सन्तापम् अनर्थं चाकरिष्यसि हर्म्यप्रासादसम्बादां नानारत्नविभूषितां द्रक्ष्यसि त्वं पुरीं लङ्कां विनष्टा मैथिलीकृते अकुर्वन्तोऽपि पापानि शूचय पापसंश्रयान्
परपापैर्विनश्यन्ति मत्स्यानागहृते यतां दिव्यचन्दनदिग्धाङ्गान् दिव्याभरणभूषितान् द्रक्ष्यस्य विहतान् भूमौ तव दोषात् राक्षसान् हृददारान् सदारां च दशविद्रवतो दिशः हदशेषान् शरणान् द्रक्ष्यसि त्वं निशाचरान् शरजालपरिक्षिप्तम् अग्निज्वालासमावृताम् प्रदग्धभवनां लङ्कां द्रक्ष्यसि त्वं न संशयः भरदाराभिमर्शात् नान्यत् पापतरं महत् प्रमदानां सहस्राणि तव राजन् परिग्रह भवस्त्वदारनिरतः स्वकुलं रक्ष राक्षस मानमृद्धिं च राज्यं च जीवितं चेष्टमात्मनः कलत्राणि च सौम्यानि मित्रवर्गं तथैव च यदीच्छसि चिरं भोक्तुं मा कृता रामविप्रियं निवार्यमानः सुकृता मया भृशं प्रसह्यसि तां यदि दर्शयिष्यसि गमिष्यसि क्षीणबलः बान्धवः यमक्षयं रामशरात् जीवितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे रामास्त्रमहिमा नाम 38 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।